अहोबिले गारुडशैलमध्ये कृपावशात् कल्पितसन्निधानं लक्ष्म्या समालिङ्गितवामभागं लक्ष्मी नृसिंहं शरणं प्रपद्ये। सभायै नमः। एकादश दिवसीय अंतर्जालीय कार्यशालायाः अस्यां सप्तमदिनाङ्के वयं स्मः। अस्मिन् दिने अस्मान् अनुगृह्णातुं समागताः सन्ति अस्माकं गुरुवर्याः नवीनमहाभागाः। तान् अहं स्वागतीकृत्य यथा सौकर्यं पाठयन्तु इति सम्प्रार्थ्य विरमामि। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। इदानीं अनुमानपरिच्छेदः। तत्र पूर्वं यथार्थानुभवः चतुर्विधः प्रत्यक्षम् अनुमितिः उपमितिः शाब्दः इति वर्णितं। ततः परं तत्करणमपि चतुर्विधम् इत्यनेन प्रत्यक्षम् अनुमानम् उपमानं शब्दः इति वर्णितम्। तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम् इति प्रमाणीभूतं यत् प्रत्यक्षं तस्य लक्षणं पुनः तस्य प्रभेदः निर्विकल्पकं सविकल्पकम् इति प्रतिपाद्य प्रत्यक्षे ज्ञाने जननीये व्यापारः कः षड्विधसन्निकर्षः इति उक्त्वा षड्विधसन्निकर्षाणामपि निरूपणं तत्र कृतम्। इदानीम् अनुमानपरिच्छेदः आरभ्यते। किं नाम अनुमानं? यथा प्रमाणीभूतं प्रत्यक्षं नाम किम् इति विचारः यथा कृतः तथैव प्रमाणीभूतं यद् अनुमानं तत्स्वरूपं किम् इति विचारः क्रियते। तत्र उक्तम् अनुमितिकरणम् अनुमानम् इति। अनुमितेः करणं यदस्ति तद् अनुमानम् इति उच्यते। तत्र का अनुमितिः इति चेत् परामर्शजन्यं ज्ञानम् अनुमितिः इति उक्तम्। किं नाम परामर्शः? व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः इति उक्तम्। का नाम व्याप्तिः? यत्र धूमः तत्र अग्निः साहचर्यनियमो व्याप्तिः। का नाम पक्षधर्मता? हेतोः पक्षवृत्तित्वं पक्षधर्मता इति उक्तम्। इदानीम् अस्माभिः यत्र चत्वारः अंशाः अनुसन्धेयाः, यावत् इमे चत्वारः अंशाः न ज्ञायन्ते तावत्पर्यन्तं भवद्भिः अनुमानं नाम किम् इति अवगन्तुं न शक्यते। क्रमेण पश्यामः। ततः प्राक् एका प्रणाली भवद्भिः अवगन्तव्या। किमिति चेत् इदानीं महानसे
भवन्तः वह्निं पश्यन्ति, धूमं च पश्यन्ति, पुनश्च वह्निधूमयोः सामानाधिकरण्यमपि भवन्तः पश्यन्ति। तच्च सामानाधिकरण्यं नियतं सामानाधिकरण्यम् इत्यपि भवन्तः पश्यन्ति। किं महानसे वयं धूमं पश्यामः, वह्निं च पश्यामः, वह्निधूमयोः यत् सामानाधिकरण्यमस्ति तत् सम्यक् नियतं पश्यामः। तत्र वह्निधूमयोः यत् सामानाधिकरण्यं साहचर्यं भवद्भिः गृह्यते महानसात् तदेव व्याप्तिग्राह इति नाम। महानसे धूमं पश्यन्ति, वह्निं च पश्यन्ति, नवीन महाभागाः न श्रूयते। मध्ये शब्दः आगच्छति। इदानीं श्रूयते वा? अधुना श्रूयते। महानसे धूमं पश्यन्ति, वह्निं च पश्यन्ति, तत्र वह्निधूमयोः यत् सामानाधिकरण्यं तदपि भवन्तः पश्यन्ति। तत् सामानाधिकरण्यज्ञानमेव व्याप्तिज्ञानं। नियतं यत् सामानाधिकरण्यम् अस्ति तदेव व्याप्तिज्ञानम् इति अत्र उच्यते। तर्हि व्याप्त्यनुभवः महानसे जातः। कालान्तरे पर्वतसमीपं गच्छामः। नवीन महाभागाः ध्वनेः न्यूनता दृश्यते। वाल्यूम् इतोपि किञ्चित् वर्धनं क्रियताम्। इदानीं श्रूयते वा? सम्यक् सम्यक् अस्ति। कालान्तरे भवन्तः पर्वतसमीपं गच्छन्ति, तथा तत्र धूमं पश्यन्ति। तदेव धूमज्ञानं पक्षधर्मताज्ञानम् इति उच्यते। पर्वते धूमदर्शनं यदस्ति तदेव पक्षधर्मताज्ञानम् इति नाम। तत् धूमदर्शनं किं करोति इति चेत् पूर्वं महानसे यः अस्माकं व्याप्ति अनुभवः जातः तादृश अनुभवजन्यं संस्कारम् उद्बोधयति। तथा च उद्बुद्धः संस्कारः किं करोति इत्युक्तौ पूर्वम् अस्माकं यः व्याप्ति अनुभवः जातः तज्जन्यं स्मरणम् इदानीं भवति। तदेव व्याप्तिस्मरणम् इति नाम। ततः किं भवति? पक्षधर्मताज्ञानं। पर्वतः धूमवान् इति पक्षधर्मताज्ञानं, वह्निव्याप्यः धूमः इति व्याप्तिस्मरणम्। एतद् उभयं मिलित्वा व्याप्तिविशिष्टपक्षधर्मताज्ञानम् इति एकं ज्ञानं भवति। नाम वह्निव्याप्य धूमवान् पर्वतः इति एकं ज्ञानं भवति। तदेव ज्ञानं परामर्शः इति उच्यते। ततः परं पर्वतः वह्निमान् इति अनुमितिर्जायते। इयमेव अनुमिति उत्पत्तिप्रक्रिया। एतत् सम्यक् अवगन्तव्यम् आदौ। एतत् ज्ञातं चेदेव
अनुमानस्वरूपं किम् अनुमानप्रकरणस्य किं तात्पर्यम् इति सर्वम् अवगन्तुं शक्यते। तथा च किमागतं प्रथमतः महानसादौ व्याप्त्यनुभवः तज्जन्यः संस्कारः भवत्येव। कालान्तरे पर्वतसमीपे पर्वते धूमदर्शनं यदस्ति तदेव पक्षधर्मताज्ञानम्। तेन च पक्षधर्मताज्ञानेन संस्कारः उद्बुद्धः भवति। उद्बुद्धेन च संस्कारेण वह्निव्याप्यः धूमः इति व्याप्तिस्मरणं जायते। तेन च स्मरणेन अस्माकं किं भवति इत्युक्तौ स्मरणेन पुनश्च पक्षधर्मताज्ञानेन मिलित्वा वह्निव्याप्य धूमवान् पर्वतः इति परामर्शः भवति। ततः पर्वतो वह्निमान् इत्याकारक अणुमितिर्भवति इति आदौ ज्ञातव्यम्। तत्र एकैकस्य ज्ञानस्य आकारः पुनः प्रतिपाद्यते। व्याप्तिज्ञानस्य आकारः वह्निव्याप्यः धूमः इति एवम् आकारकं ज्ञानं व्याप्तिज्ञानम् इति उच्यते। पक्षधर्मताज्ञानस्य आकारः पर्वतः धूमवान् इत्याकारकं ज्ञानम्। परामर्शस्य आकारः वर्तते वह्निव्याप्य धूमवान् पर्वतः इत्याकारकः परामर्शः। अनुमितेः आकारः भवति पर्वतः वह्निमान् इति। तर्हि अत्र एकवारम् अनुमानप्रयोगस्य स्वरूपमपि भवद्भिः ज्ञातव्यम्। पर्वतः वह्निमान् धूमात् यथा महानसम्। अयञ्च दृष्टान्तः महानसः इति दृष्टान्तः। पक्षः वर्तते यत्र साध्यं साध्यते सः पक्षः, अथवा यत्र साध्यस्य सन्देहो विद्यते सः पक्षः संदिग्धसाध्यवान् पक्षः इति अग्रे आगच्छति। यस्मिन् भवतां साध्यस्य वह्नेः सन्देहः विद्यते सः पक्षः इति उच्यते। साध्यं नाम यद् भवतां शिशाधैषितं तत् साध्यं। वह्निः भवतां शिशाधीशितः पदार्थः चेत् तर्हि वह्निः साध्यः इति उच्यते। हेतुः हेतुः धूमः हेतुः। धूमः हेतुः। नवीन महाभागः श्रूयते इदानीम्? इदानीं श्रूयते। पूर्वं ध्वनिः न्यूनः आसीत्। पूर्वं न श्रुतं वा? भोः श्रूयते वा भवताम्? सन्ति वा भवन्तः? अस्मि तत् कदाचित् इदानीमपि ध्वनिः न्यूना एव अस्ति। एकवारं बहिः गत्वा पुनः आगच्छामि वा? नावगम्यते। इदानीं श्रूयते वा? इदानीं सम्यक् श्रूयते। तथा च किम् आगतम् इत्युक्तौ
पर्वतः वह्निमान् धूमात् यथा महानसम् इति अनुमानप्रयोगः। अत्र पक्षः पर्वतः, साध्यं वह्निः, हेतुः धूमः, दृष्टान्तः महानसः। पक्षः नाम किम् इति चेत् यत्र साध्यं भवद्भिः साध्यते सः पक्षः, अथवा यत्र भवतां साध्यं सन्दिग्धमस्ति, सन्दिग्धं साध्यं यत्र साध्यते सः पक्षः, अत एव सन्दिग्धसाध्यवान् पक्षः इति उच्यते। इदानीं पर्वतपक्षः, तत्र पर्वते एव खलु वह्निः साध्यते अस्माभिः, तर्हि यत्र साध्यं वह्निः साध्यते सः पक्षः पर्वतः। साध्यं नाम किम् इति चेत् यत् शिशाधीशितम्, इदानीं पर्वते वह्निः शिशाधीशितः, साधयितुम् इष्टः, अतः यत् साधयितुम् इष्टं तत् साध्यम् इति उच्यते। हेतुः, तत्र पक्षे पर्वते वह्नौ साध्ये यद् अनुमापकमस्ति तदेव लिङ्गं हेतुः इति पर्यायेन उच्यते। तत्र धूमः एव वह्न्यनुमापकः, तर्हि धूमः पर्वते अस्ति चेत् तर्हि धूमजनकः यः वह्निः सोऽपि पर्वते अस्ति इति अस्माभिः अवगम्यते, ज्ञायते। तदेव ज्ञानम् अत्र अनुमितिः इति उच्यते अस्माभिः। तर्हि पक्षः नाम ज्ञातं, साध्यं नाम ज्ञातं, हेतुः इत्युक्तौ ज्ञातं, दृष्टान्तः यथा महानसः। तत्र दृष्टान्ते महानसे किमस्ति? हेतुः वर्तते, धूमः वर्तते, वह्निरपि वर्तते इति दृष्टान्ते अस्माभिः ज्ञातम्। तर्हि प्रकृतपक्षे पर्वते हेतुः धूमः अस्ति इति ज्ञातं चेत् किं सिद्ध्यति? वह्निः पर्वते वर्तते इति सिद्ध्यति इति ज्ञानमेव अनुमितिः इति अस्माभिः उच्यते। तथा च अनुमितिकरणम् अनुमानम्, परामर्शजन्यं ज्ञानम् अनुमितिः। व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः, साहचर्यनियमो व्याप्तिः, व्याप्यस्य पक्षवृत्तित्वं पक्षधर्मता इति इमे अंशाः उक्ताः। इदानीं न्यायबोधिनी अनुसारेण चिन्तयामः। अनुमानं लक्षयति अनुमितिः। अनुमितिः कार्यं, व्याप्तिज्ञानं करणं, परामर्शः व्यापारः। तदेव अनुमितिफलं कार्यम् इत्यर्थः। अनुमितिरूपफले जननीये करणं विद्यते व्याप्तिज्ञानं। मध्ये व्यापारकः परामर्शः व्यापारः। पूर्वमेव उक्तं व्यापारत्वं नाम किं? तज्जन्यत्वे सति तज्जन्यजनकत्वरूपं व्यापारत्वं। तत् नाम करणत्वेन अभिमतं व्याप्तिज्ञानं स्वीकर्तव्यं। व्याप्तिज्ञानेन जन्यते परामर्शः। पुनश्च व्याप्तिज्ञानजन्य अनुमितौ अपि जनकः विद्यते परामर्शः इति कृत्वा व्याप्तिज्ञानजन्यत्वे सति ज्ञानत्वं किम्? अनुमानस्य लक्षणम्, अनुमितेः लक्षणं। तदेव अत्र उच्यते अनुमितौ व्याप्तिज्ञानं करणं
परामर्शः व्यापारः अनुमितिफलं कार्यम् इत्यर्थः। तर्हि परामर्शस्य व्याप्तिज्ञानजन्यत्वे सति व्याप्तिज्ञानजन्य अनुमितिजनकत्वात् तज्जन्यत्वे सति तज्जन्यजनकत्वरूपं व्यापारत्वम् आगतमेव परामर्शस्य। तर्हि परामर्शो व्यापारः। तर्हि अनुमानस्य किं लक्षणं चेत् अनुमितिकरणत्वम्। अनुमानं नाम किम् इति उच्यते भवद्भिः? व्याप्तिस्मरणं व्याप्तिज्ञानमेव अनुमितिकरणम् इति उच्यते अस्माभिः। एतस्य परामर्शरूपव्यापारद्वारा अनुमितिं प्रति असाधारणकारणतया अनुमितिकरणत्वम् उपपन्नम्। कारणं नाम किम्? व्यापारवत् असाधारणकारणं करणम्। व्यापारवत् इत्युक्तौ कोऽर्थः? व्यापारजनकम् इत्यर्थः। तर्हि व्याप्तिज्ञानं किं करोति? व्यापारं जनयित्वा अनुमितिं जनयति इति कृत्वा तत् किं जातम्? अनुमितिकरणम् अनुमानम् इति जातम्। अनुमितिकरणत्वम् अनुमानस्य लक्षणम्। अनुमानं नाम व्याप्तिज्ञानम्। एतस्य परामर्शरूपव्यापारद्वारा अनुमितिं प्रति असाधारणकारणतया अनुमितिकरणत्वम् उपपन्नम् इति। इतः परं श्रूयते वा भवतां? श्रूयते, सम्यक् श्रूयते। परामर्शजन्यमिति अनुमितेः लक्षणम् उच्यते। परामर्शजन्यत्वे सति ज्ञानत्वम् अनुमितेः लक्षणम्। परामर्शजन्यत्वविशिष्टज्ञानत्वम् अनुमितेः लक्षणम्। परामर्शः नाम वह्निव्याप्य धूमवान् पर्वतः व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः। वह्निव्याप्तिविशिष्टः धूमः तद्वान् पर्वतः पक्षधर्मता ज्ञानं। तर्हि वह्निव्याप्तिविशिष्टपक्षधर्मता ज्ञानं वह्निव्याप्य धूमवान् पर्वतः इत्याकारकं ज्ञानं किमिति उच्यते? परामर्शः इति उच्यते। अत्र ज्ञानत्वमात्र उपादाने यदि परामर्शजन्यं ज्ञानम् अनुमितिः इति उच्यते चेत्, यदि ज्ञानम् अनुमितिः इति उच्यते चेत् प्रत्यक्षमपि ज्ञानमेव, उपमितिरपि ज्ञानमेव, शाब्दबोधोऽपि ज्ञानमेव, तथा च प्रत्यक्षादौ अतिव्याप्तिः ज्ञानत्वमात्रोक्तौ। अतः तद्वारणाय अतिव्याप्तिवारणाय परामर्शजन्यत्वम् इति दलं दत्तम्। इदानीं प्रत्यक्षं वा उपमितिर्वा शाब्दबोधो वा परामर्शजन्यः न भवति। कुतः? प्रत्यक्षम् इन्द्रियजन्यम्, उपमानं सादृश्यादिज्ञानजन्यं, शाब्दबोधः शब्दज्ञानजन्यः, तथा च अनुमानपरामर्शजन्यत्वं प्रत्यक्षे वा उपमितौ वा शाब्दबोधे वा न भवति इति कृत्वा परामर्शजन्यत्वं कुत्र भवति इति चेत् अनुमिता एव भवति। तदेव उक्तं तद्वारणाय परामर्शजन्यत्वे सति इति विशेषण उपादानम्। परामर्शजन्यत्वं तदेव भवतु। परामर्शजन्यत्वम् अनुमितेः लक्षणम् इति भवतु इति चेत् तदपि वक्तुं न शक्यते। कुतः? ध्वंसं प्रति प्रतियोगिनः कारणत्वात् इति इतः पूर्वं श्रावितमस्माभिः। घटध्वंसः जननीयश्चेत् घटः अपेक्षते, पटध्वंसः जननीयश्चेत् पटः अपेक्षते। घटध्वंसं प्रति घटः कारणं, पटध्वंसं प्रति पटः कारणं। घटजन्यः भवति घटध्वंसः, पटजन्यः भवति पटध्वंसः।
तद्वत् परामर्शध्वंसः परामर्शजन्यः भवति इति कृत्वा परामर्शजन्यत्वं परामर्शध्वंसे वर्तते इति अतिव्याप्तिः। तत्परिहारार्थं ज्ञानत्वं तथा च परामर्शजन्यं ज्ञानम् अनुमितिः इति लक्षणार्थः लब्धः। तत्परम् अनुमितिलक्षण घटकीभूत परामर्शलक्षणं व्यासष्टे व्याप्तिविशिष्टेति। अनुमितिलक्षणं किं? परामर्शजन्यं ज्ञानम् अनुमितिः। तल्लक्षणघटकः यः परामर्शः तत्स्वरूपम् इदानीम् उच्यते। किमिति? व्याप्तिविशिष्टपक्षधर्मता ज्ञानं परामर्शः। यथा वह्निव्याप्य धूमवान् अयं पर्वतः इति ज्ञानं परामर्शः। तज्जन्यं पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः। इदानीम् अनुमितिलक्षणं यदुक्तं परामर्शजन्यं ज्ञानम् अनुमितिः इति यदुक्तम्, अत्र घटकीभूतः यः परामर्शः विद्यते तस्य लक्षणं व्यासष्टे आधत्ते निरूपयिष्यते। किमिति? व्याप्तिविशिष्टेति। तस्य विग्रहः व्याप्तिविशिष्टपक्षसमताज्ञानम् इति पदमस्ति। तत्र कर्मधारे क्रियते। व्याप्तिविशिष्टञ्च तत् पक्षधर्मता ज्ञानञ्च व्याप्तिविशिष्टपक्षधर्मता ज्ञानम् इति कर्मधारयः। तत्र विशिष्टपदस्य कः अर्थः चेत् प्रकारतानिरूपकपरत्वात् पक्षधर्मतायाः ज्ञानम् इत्यत्र सत्याः विषयत्वबोधनात् धर्मदापदस्य सम्बन्धार्थकत्वात् कर्मधारय समासेन समस्यमानपदार्थयोः अभेदसंसर्गलाभश्च व्याप्तिप्रकारक अभिन्नं यत् पक्षसम्बन्धी विषयकं ज्ञानं तत्परामर्शः इति लभ्यते। स्पष्टम् अत्र चिन्तयन्तु। व्याप्तिविशिष्टञ्च तत् पक्षधर्मता ज्ञानम् इति एकं वाक्यं। तस्य विग्रहः व्याप्तिविशिष्टञ्च तत् पक्षधर्मता ज्ञानञ्च इति कर्मधारये समासः। अत्र विशिष्ट इत्यस्य कः अर्थः? प्रकारता निरूपकम् इत्यर्थः। तर्हि व्याप्तिविशिष्टम् इत्यस्य किम् आगतं? व्याप्तिप्रकारकम्, व्याप्तिनिष्ठप्रकारता निरूपकम् इति अर्थः लब्धः। व्याप्तिनिष्ठप्रकारता निरूपकं पक्षसम्बन्धिज्ञानम् अथवा पक्षधर्मता ज्ञानम् एतदेव परामर्शः इति उच्यते। एकमेव ज्ञानम् इत्यर्थः। व्याप्तिप्रकारताकम् अथवा व्याप्तिप्रकारताक अभिन्नं यत् पक्षधर्मता ज्ञानम् तत् ज्ञानं परामर्शः इति उच्यते। अत्र विशिष्टपदस्य प्रकारतानिरूपकपरत्वात् पक्षधर्मतायाः ज्ञानं पक्षधर्मता ज्ञानम् इति षष्ठी तत्पुरुषसमासः। तत्र पक्षधर्मतायाः इत्यस्य षष्ट्याः विषयकत्वम् अर्थः, तथा च पक्षधर्मता विषयकं ज्ञानम् इत्यर्थः। तत्र धर्मता इति शब्दस्य सम्बन्धार्थकत्वं विद्यते। तर्हि पक्षसम्बन्धविषयकं ज्ञानं व्याप्तिप्रकारकाभिन्नं
पक्षसम्बन्धविषयकं यज्ञानं विद्यते तत् परामर्शः इति एवमर्थः लभ्यते। कर्मधारय समासेन समस्यमानपदार्थयोः अभेदसंसर्गलाभाश्च। कर्मधारय समासस्थले समस्यमानयोः द्वयोः पदार्थयोः अन्वयबोध सामग्री का इत्युक्तौ अभेद ज्ञानादिघटिता सामग्री एव। तथा च व्याप्तिप्रकारक अभिन्नं यत् पक्षसम्बन्धिविषयकं ज्ञानं तदेव अत्र परामर्शः इति उच्यते। तथा च व्याप्तिप्रकारक अभिन्नं यत् पक्षसम्बन्धिविषयकं ज्ञानं तत् परामर्शः इति अर्थः आयाति। एवं सति भूमः वह्निव्याप्तः आलोकवान् च पर्वतः इति समूहालम्बनज्ञानमस्ति। धूमः वह्निव्याप्यः आलोकवान् पर्वतः इति समूहालम्बने अयुक्तपरामर्शलक्षणमस्ति इति अतिव्याप्तिः तद्वारणाय किमस्ति इत्याकारकसमूहालम्बनेऽपि उक्तपरामर्शलक्षणमस्ति इति अतिव्याप्तिः। किं परामर्शः कः? व्याप्तिविशिष्टपक्षधर्मताज्ञानं परामर्शः। तत् यावत् न परिष्क्रियते नाम व्याप्तिप्रकारकभिन्नं यत् पक्षसम्बन्धिविषयकं तज्ज्ञानं परामर्शः इति उक्तम्। यदि एवं नोच्यते केवलं व्याप्तिः पक्षधर्मता च भासते इत्येवमेव उच्यते चेत् किं भविष्यति? वह्निव्याप्य धूमवान् पर्वतः, वह्निव्याप्य धूमः आलोकवान् पर्वतः इति समूहालम्बनज्ञानादपि अनमित्यापत्तिः। कुतः? तज्ज्ञानं व्याप्तिविषयकं च वर्तते, पक्षधर्मताविषयकं च वर्तते इति कृत्वा तथाविधज्ञानात् अनमित्यापत्तिः। अतः तद्वारणाय किम् उच्यते? निरूप्य निरूपकभावापन्नं किञ्चित् ज्ञानं वक्तव्यम्। किं तत् चेत् पक्षतावच्छेदक पक्षनिष्ठविशेष्यता निरूपिता या हेतुनिष्ठप्रकारता तन्निष्ठा अथवा तन्निरूपिता या व्याप्तिनिष्ठप्रकारता तच्चालिज्ञानं परामर्शः इति। पश्यन्तु, वह्निव्याप्य धूमवान् पर्वतः इति परामर्शे किमपेक्षितं? पक्षनिष्ठविशेष्यता निरूपितत्वम् आवश्यकम्। पुनश्च वह्निव्याप्य धूमवान् पर्वतः इत्यत्र पर्वतांशे धूमः प्रकारः, तथा च धूमनिष्ठप्रकारताकं ज्ञानम् अपेक्षितं। पुनः तदंशे व्याप्तिः प्रकारः, तन्निष्ठ व्याप्तिनिष्ठविशेष्यता व्याप्तिनिष्ठप्रकारता निरूपकं ज्ञानं भवति। इदं ज्ञानं वह्निव्याप्यो धूमः इत्याकारकम् अनुभवात्मकं ज्ञानं परामर्शः भवति इति उक्तम्। तदेव अत्र उच्यते पक्षनिष्ठविशेष्यता निरूपिता या हेतुनिष्ठा प्रकारता तन्निरूपिता या व्याप्तिनिष्ठा प्रकारता तच्चालिज्ञानं परामर्शः इति निष्कर्षः। यदि उभयपरामर्शे यदि इति नास्ति, एतादृशपरामर्शजन्यत्वे सति ज्ञानत्वम् अणुमितेः लक्षणम् इति कथयन्ति। तथा च एतादृशपरामर्शजन्यत्वे सति ज्ञानत्वम् अणुमितेः लक्षणम् इति उच्यते।
इदानीम् अग्रिमविषयः तथा च इदानीम् एतावत्पर्यन्तं किं सिद्धम् इत्युक्तौ परामर्शस्य लक्षणं किं ततो किं व्याप्तिविशिष्टप्रकारताका अभिन्नं पक्षधर्मता ज्ञानं परामर्शः इति पूर्वं सिद्धम्। इदानीम् अनुमितिः अथवा अनुमितिपरामर्शयोः विशिष्य कार्यकारणभावः परामर्शजन्यं ज्ञानम् अनुमितिः इति उक्तम्। परामर्शः कुत्र जायते अनुमितिः कुत्र जायते इति किञ्चित् कार्यकारणभावः वक्तव्यः। तत्र उच्यते अनुमितिर्नाम ज्ञानं तत् समवायसम्बन्धेन आत्मनि अस्ति। तत्रैव आत्मनि समवायसम्बन्धेन कार्यं स्मरणं जायते इति कृत्वा उक्तलक्षणस्य परामर्शे अव्याप्त्यापत्तिः इति दातुं न शक्यते। किं तत्र परामर्शजन्यत्वे सति ज्ञानत्वं तावत् अवश्यं भवत्येव। इदानीं परामर्शजन्या अनुमितिः इति उच्यते चेत् अनुमितिं प्रति परामर्शः कया विधया कारणं कथं कारणं चेत् परामर्शः यस्मिन् आत्मनि समवायसम्बन्धेन भवति तस्मिन्नेव आत्मनि समवायसम्बन्धेन अनुमितिर्जायते इति कृत्वा अयं कार्यकारणभावः विवक्षितः। तद् किञ्चित् विस्तृतरूपेण अत्र प्रतिपाद्यते। इदानीम् अनुमितेः आकारः कः? पर्वतः संयोगेन वह्निमान् इति आकारः। तत्र उद्देश्यं किं? पर्वतः। पर्वतनिष्ठा उद्देश्यता। किं विधेयं? पर्वते किं विधीयते? वह्निः विधीयते। तर्हि वह्निनिष्ठा विधेयता। वह्निः केन सम्बन्धेन विधीयते? संयोगसम्बन्धेन विधीयते। तथा च संयोगसम्बन्धावच्छिन्ना विधेयता। तथा च पर्वतत्वावच्छिन्न उद्देश्यता निरूपित। संयोगसम्बन्धावच्छिन्न वह्नित्वावच्छिन्न विधेयताक अनुमितित्वावच्छिन्नं प्रति किं कारणम् इत्युक्तौ वह्नित्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारता निरूपित धूमत्वावच्छिन्न प्रकारता निरूपित पर्वत्वावच्छिन्न विशेषताशाली निर्णयः कारणम्। पश्यन्तु अत्र परामर्शकारणम् अनुमितिं प्रति पर्वतः वह्निमान् इत्याकारक अनुमितिं प्रति परामर्शकारणं तत्र चिन्ता नास्ति। तत्र परामर्शः कीदृशः भवद्भिरुच्यते नाम वह्निव्याप्य धूमवान् पर्वतः इति परामर्शस्य आकारः। तत्र विशेषांशः कः? पर्वतः। तत्र प्रकारः कः? धूमः। तत्र प्रकारः कः? व्याप्तिः। तत्र प्रकारः कः? वह्निः। तथा च वह्नित्वावच्छिन्न प्रकारता निरूपिता विशेष्यता। तन्निरूपिता विशेष्यता कुत्र भवति? धूमे भवति। तन्निरूपित विशेष्यता कुत्र भवति? पर्वते भवति। तथा च पर्वतनिष्ठ विशेष्यता निरूपिता या प्रकारता इत्युक्तौ अत्र अन्यः यः वर्तते तद्ग्राह्यः। किं? वह्निव्याप्य धूमवान् पर्वतः इति परामर्शस्य आकारः। तत्र पर्वतः विशेष्यं, तत्र प्रकारः वर्तते धूमः, तत्र प्रकारः वर्तते व्याप्तिः, तत्र प्रकारः वर्तते वह्निः। तथा च वह्निनिष्ठप्रकारता निरूपिता या प्रकारता नाम व्याप्तिनिष्ठप्रकारता। तथाविध व्याप्तिनिष्ठप्रकारता निरूपिता या प्रकारता नाम धूमनिष्ठप्रकारता। तत्र धूमं प्रति पर्वतः विशेष्यः इति कृत्वा धूमत्वावच्छिन्नप्रकारता निरूपितविशेष्यता इत्युक्तौ पर्वतत्वावच्छिन्नविशेष्यता। तथा च वह्निव्याप्य धूमवान् पर्वतः इति व्याप्ति किं परामर्शज्ञाने
उक्तरीत्या समन्वयः इति। तथा च किमागतम् उद्देश्य अनुमितिं प्रति नाम पर्वतत्वावच्छिन्न उद्देश्यता निरूपित संयोगसम्बन्धावच्छिन्न वन्यत्वावच्छिन्न विधेयताशाली अनुमितिं प्रति वन्यत्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न प्रकारता निरूपित धूमत्वावच्छिन्न प्रकारता निरूपित किम इदन्त्वावच्छिन्न विशेष्यता पर्वत्वावच्छिन्न विशेष्यताशाली ज्ञानमस्ति किं वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानमस्ति तथैव अत्र उपपादनीयम्। एतादृशपरामर्शः एव करणम् इति उच्यते। अत्र एकः मतभेदः एतस्मिन् सन्दर्भे प्रतिपाद्यते। कः इत्युक्तौ श्रूयते वा भवताम्? भोः श्रूयते? श्रूयते। एकः मतभेदः जगदीशतर्कालङ्काराणां मतमिदम् इति उच्यते। समानाधिकरणयोः विषयतयोः अवच्छेद्य अवच्छेदकभावः इति न्यायः वर्तते। किमस्ति, कुत्र कथं वा समन्वयः करणीयः इति चेत् पश्यन्तु। वह्निव्याप्य धूमवान् पर्वतः इति ज्ञानस्य आकारः। तत्र व्याप्तिः विशेष्यमपि भवति, व्याप्तिः प्रकारोऽपि भवति। विशेष्यं नाम किं प्रति? वह्निं प्रति विशेष्यं व्याप्तिः, धूमं प्रति विशेषणं प्रकारः भवति व्याप्तिः। तर्हि किमागतं? वह्नित्वावच्छिन्न प्रकारता निरूपिता या विशेष्यता व्याप्तिनिष्ठा विशेष्यता, तत्रैव व्याप्तौ धूमत्वावच्छिन्न विशेष्यता निरूपित व्याप्तिनिष्ठ प्रकारतापि अस्ति इति कृत्वा व्याप्तौ विशेष्यतापि अस्ति प्रकारतापि अस्ति। तर्हि समानाधिकरणयोः विषयतयोः विशेष्यता प्रकारतयोः किं स्वीक्रियते? अवच्छेद्य अवच्छेदकभावः स्वीक्रियते इति एकपक्षः। अवच्छेद्य अवच्छेदकभावः न स्वीक्रियते परन्तु अभेदः स्वीक्रियते इति अपरपक्षः। अवच्छेद्य अवच्छेदकभावः स्वीक्रियते इति प्रथमपक्षः एव अत्र उपपाद्यते। तथा च वह्नित्वावच्छिन्न प्रकारता निरूपित विशेष्यता अवच्छिन्ना धूमनिष्ठा या विशेष्यता धूमनिष्ठा या प्रकारता तथाविध प्रकारता निरूपित विशेष्यता कुत्र अस्ति? धूमे अस्ति इति कृत्वा समन्वयः। तथा च किम् आगतं? वह्नित्वावच्छिन्न प्रकारता निरूपित विशेष्यता अवच्छिन्ना या प्रकारता व्याप्तिनिष्ठ प्रकारता तन्निरूपित विशेष्यता धूमत्वावच्छिन्ना इति एवम् उपपाद्यते। तत्र वह्नित्वावच्छिन्न प्रकारता निरूपित व्याप्तित्वावच्छिन्न विशेष्यतायाः धूमत्वावच्छिन्न विशेष्यता निरूपित व्याप्तित्वावच्छिन्न प्रकारतायाश्च अभेद अनङ्गीकर्तृमते यैः अभेदः नोच्यते तन्मते उच्यते। तर्हि तन्मते परामर्शस्य स्वरूपं किं? वह्नित्वावच्छिन्न प्रकारता निरूपित विशेष्यत्वावच्छिन्ना व्याप्तित्वावच्छिन्न प्रकारता निरूपित विशेष्यत्वावच्छिन्ना धूमत्वावच्छिन्न प्रकारता निरूपित पर्वतत्वावच्छिन्न विशेष्यताशाली ज्ञानं परामर्शः इति उच्यते। अयमेव परामर्शः अनुमितौ कारणम् इति उच्यते। अत्र आकारः कः? परामर्शस्य आकारः कः इत्युक्तौ वह्निं व्याप्य धूमवान् पर्वतः
इति परामर्शस्य आकारः। इतः परं व्याप्तिलक्षणं चिन्त्यते। यत्र यत्र धूमः तत्र तत्र अग्निः इति साहचर्यनियमो व्याप्तिः। यत्र यत्र इत्यनेन पदवीप्सा कृता। तेन किं लभ्यते इत्युक्तौ धूमादिकरणेषु सर्वेषु वन्यधिकरणता लभ्यते। नाम धूमादिकरणतां व्यापकं यद्यदस्ति सर्वमपि किं भवति वन्यधिकरणता भवति। धूमादिकरणतासु यावत्सु वन्यमत्वलाभायैव यावत् इति पदं दत्तं। यावत् इत्युक्तौ कस्य यत्र यत्र इति वीप्सायाः अर्थः। तथा च यत्र पदवीप्सया धूमादिकरणे यावती वन्यमत्वलाभाय यावत्पदमहिम्ना यद्यद् धूमादिकरणं तत्सर्वमपि वन्यधिकरणम् इति कथनेन किम् अर्थः लभ्यते? यत्र यत्र धूमः तत्र तत्र अग्निः इति अर्थः लभ्यते। तदेव अत्र उच्यते। पदवीप्सया प्रकृत धूमादिकरणे यावती वन्यमत्वलाभाय यावत्पदमहिम्ना वन्नेः धूमं व्यापकत्वं लब्धम्। तर्हि यत्र यत्र धूमः तत्र तत्र अग्निः इति धूमं प्रति धूमः यत्र यत्र विद्यते तत्र सर्वत्रापि वह्निः वर्तते इति अर्थात् अवगम्यते। तथा च किम् आगतं साहचर्यनियमो व्याप्तिः इत्यस्य परिष्कारः एवमेव चिन्तनीयः। किमिति? धूमं व्यापक वह्निसमानाधिकरणः यो धूमं व्यापक वह्निसमानाधिकरणः यः सः वह्निव्याप्यः इति एवम् उपमानं कृतं भवति। इदानीं नियतत्वं किं? पूर्वतनपाठे एव उक्तम्। अन्यथा सिद्धिनियता पूर्ववर्तिनः इति अस्ति। तद्वत् नियतत्वं नाम किम् इति चेत् व्यापकत्वं। किं नाम व्यापकत्वं? तत्समानाधिकरण अत्यन्ताभाव अप्रतियोगित्वम्। एतदेव व्यापकत्वम्। एतदेव व्यापकत्वम्। तथा च धूमं व्यापक वह्निसमानाधिकरणः धूमः इति ज्ञानमेव व्याप्तिज्ञानम् इति उच्यते। तत्र व्यापकत्वं नाम किम् इति चेत् तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वम्। तर्हि धूमादिकरणवृत्ति अत्यन्ताभाव अप्रतियोगी यत् साध्यं तत्सामानाधिकरण्यं व्याप्तिः। धूमनियत वह्निसामानाधिकरण्यं व्याप्तिः इत्यर्थः। तत्र वह्नौ धूमव्यापकत्वं विशेषणं दत्तं। किं तत् धूमव्यापकत्वं चेत् धूमसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वम् इति प्रथमपरिष्कारः। तस्यैव निष्कर्षः भवति धूमादिकरणवृत्ति अत्यन्ताभाव प्रतियोगिता अनवच्छेदकत्वम् इति। समन्वयः क्रियते। वह्निव्याप्यः धूमः इत्युक्ते कोऽर्थः? धूमनियतः वह्निः भवति इत्यर्थः। कथं सः अर्थः लभ्यते? एवं धूमादिकरणं महानसादिकं तद्वृत्तीयो अभावः न हि वन्यभावः अपि तु घटाभावः। तत्प्रतियोगी घटः अप्रतियोगी धूमः प्रतियोगिता घटनिष्ठा प्रतियोगितावच्छेदकं घटत्वं
प्रतियोगिता अनवच्छेदकं धूमत्वम् इति अत्र अर्थः लभ्यते। तथा हि धूमादिकरणे पर्वतमहांसादौ वर्तमानः यो अभावः घटत्वाद्यवच्छिन्न प्रतियोगिताकः न तु अन्यत्वावच्छिन्न प्रतियोगिताकः। कुतः? तत्र धूमादिकरणे वह्नेः सत्त्वात् वह्निर्नास्ति इति प्रतिसाक्षिक अभावः तत्र न भवति, किन्तु घटाभावः तत्प्रतियोगी घटः अप्रतियोगी साध्यं वह्निः प्रतियोगिता घटनिष्ठा प्रतियोगिता अनवच्छेदिका किं वह्नित्वनिष्ठा इति कृत्वा किम् आगतम्? धूमसामानादिगण्यं वह्नौ अस्ति इति अर्थः आगतः। तथा च धूमं व्यापक वह्निसामानादिगण्यं व्यापकत्वं वह्नौ वर्तते। तथा च धूमं व्यापक वह्निसामानादिगण्यं व्याप्तिः इति फलितम्। सन्देहः अस्ति वा? सन्देहः अस्ति चेत् प्रष्टुं शक्यते भोः। इति अन्वयव्याप्तिः सिद्धान्त अनुसारेण पूर्वपक्षव्याप्तिर्नाम किम् इति किञ्चित् विवरणं दीयते। सम्यक् सावधानं श्रोतव्यम्। पूर्वपक्षव्याप्तिस्तु साध्याभाववत् अवृत्तित्वम्। नाम साध्यतावच्छेदक संबंधावच्छिन्न साध्यतावच्छेदकावच्छिन्न प्रतियोगितावच्छेदक संबंधावच्छिन्न प्रतियोगितावच्छेदक अवच्छिन्न वैयधिकरण्यावच्छिन्न अभावन्निरूपित हेतुतावच्छेदक संबंधावच्छिन्न वृत्तित्वावच्छिन्न प्रतियोगिता का अभावः व्याप्तिः इत्यर्थः। तच्च केवलान्वयिनी अव्याप्तमिति सिद्धान्तानुसरणम्। अस्माभिः पूर्वपक्षव्याप्तिः सिद्धान्तव्याप्तिः इति उच्यते। तत्पूर्वं यत् प्रदर्शितं सा सिद्धान्तव्याप्तिः। धूमं व्यापक वह्निसामानादिगण्यं हेतुव्यापक साध्यसामानादिगण्यम् इति या व्याप्तिरस्ति सा तावत् सिद्धान्तव्याप्तिः इति उच्यते। पूर्वपक्षव्याप्तिलक्षणं किम् इति चेत् साध्याभाववद् आवृत्तित्वं। साध्याभाववद् आवृत्तित्वं समन्वयः क्रियते। साध्यं वह्निः साध्याभावः वह्न्यभावः तद्वान् सदः तद्वृत्तित्वं मेनशैवालादौ आवृत्तित्वं धूमे अस्ति इति साध्याभावद आवृत्तित्वं व्याप्तिः वह्निनिरूपिता इयं व्याप्तिः इयञ्च धूमे वर्तते इति केचन कथयन्ति। परन्तु सा च पूर्वपक्षव्याप्तिः परिष्कृता चेदपि सा च केवलान्वयिनी अव्याप्ता भवति। कथम् इति चेत् साध्यं केवलान्वयी साध्यस्थलं किम् इति आदौ ज्ञातव्यम्। इदं वाच्यं ज्ञेयत्वात् इति स्थलम्। तत्र इदं वाच्यं ज्ञेयत्वात् इति केवलान्वयी साध्यकस्थलं तत्र साध्यतावच्छेदकं वाच्यत्वं तदवच्छिन्न प्रतियोगिता का अभावः दुर्लभः इति कृत्वा सिद्धान्तलक्षणं परित्यज्य पूर्वपक्षव्याप्तिलक्षणं परित्यज्य सिद्धान्तव्याप्तिलक्षणं प्रति अनुधावनं क्रियते इति। तत्र विशेषणानि सर्वाणि निक्षेपणीयानि। साध्याभावो नाम साध्यतावच्छेदक अवच्छिन्न साधितावच्छेदक संबंधावच्छिन्न प्रतियोगिता का अभावः।
तस्मिन् अभावे प्रतियोगी वैयधिकरण्यम् इति एकं विशेषणं दीयते। तथा च साधितावच्छेदकसम्बन्धावच्छिन्न साधितावच्छेदकावच्छिन्न प्रतियोगिता का अभावः यः अस्ति सः प्रतियोगी व्यधिकरणः। तथाविध अभाववद् आवृत्तित्वमेव अत्र पूर्वपक्षव्याप्तिः इति उच्यते। एतच्च केवलान्वयिनी अव्याप्तम्। पूर्वपक्षव्याप्तिलक्षणस्य कुत्र अव्याप्तिः चेत् केवलान्वयिनी साध्यकसद्धेतौ अव्याप्तिः। अतः तत्परिहारार्थं सिद्धान्तलक्षणमेव अस्माभिः आश्रियते। सिद्धान्तलक्षणे यः कोऽपि दोषः अस्ति चेत् तत् दीतिकारेण परिह्रियते इति अभिप्रायः। एतावता सिद्धान्तव्याप्तिलक्षणं पूर्वपक्षव्याप्तिलक्षणं च समाप्तम्। इतः परम् अनुमानं विभजते। स्वार्थम् अनुमानं द्विविधम्। स्वार्थं परार्थं च। स्वार्थं स्वानमिति हेतुः तथा हि स्वयमेव भूयो दर्शनेन यत्र यत्र धूमः तत्र तत्र अग्निरिति महानसादौ व्याप्तिं गृहीत्वा पर्वतसमीपं गतः तद्गते च आदौ सन्दिहानः पर्वते धूमं पश्यन् व्याप्तिं स्मरति। यत्र यत्र धूमः तत्र अग्निरिति। तदनन्तरं मन्निव्याप्य धूमान् पर्वतः इति परामर्शो जायते इति। तदनन्तरं मन्निव्याप्य धूमवान् पर्वत इति ज्ञानम् उत्पद्यते। अयमेव लिङ्गपरामर्शः इत्युच्यते। ततः परं तस्मात् परामर्शात् पर्वतो वह्निमान् इति ज्ञानम् अनुमितिः उत्पद्यते। तदेतत् स्वार्थानुमानम् इति। एतदेव आदौ मया प्रतिपादितमासीत्। भवद्भिः आदौ महानसादौ वह्निः नाम किं धूमः नाम किं तयोः सामानादिगण्यनिश्चयः प्राग् भवद्भिः अनुभूयते। ततः परं किं भवति तत्र सा एव व्याप्तिः। तां गृहीत्वा व्याप्तिं गृहीत्वा पर्वतसमीपं गतः कालान्तरे। तद्गते च पर्वतसमीपे गतवान् एवं गमनानन्तरं तस्य सन्देहो जातः। अग्नौ सन्दिहानः पर्वते धूमं पश्यन् तदेव पक्षधर्मताज्ञानम् इति उच्यते। तदेव धूमं पश्यन् व्याप्तिं स्मरति। धूमदर्शनं व्याप्तिविधया स्मारकमस्ति। ततः परं किं स्मर्यते? व्याप्तिः स्मर्यते नाम किं स्मर्यते? यत्र धूमः तत्र अग्निः इति व्याप्तिः तेन स्मर्यते। तदनन्तरं व्याप्तिज्ञानमपि सम्पादितं पक्षधर्मताज्ञानमपि सम्पादितं। तर्हि तदनन्तरं व्याप्तिविशिष्टपक्षधर्मताज्ञानम् इति एकः परामर्शः जायते। सः परामर्शः एव लिङ्गपरामर्शः इति उच्यते। तस्मात् परामर्शात् जायते किमिति पर्वतः वह्निमान् इति अनुमितिर्जायते। तर्हि पर्वतः वह्निमान् इति अनुमितिं प्रति कारणं परामर्शः। परामर्शं प्रति कारणं व्याप्तिज्ञानं। व्याप्तिज्ञानं प्रति कारणं व्याप्ति अनुभवः। सः महानसादौ सङ्गृहीतः इति सर्वम् अत्र अवलोकनीयम्। तथा च एतदेव स्वार्थानुमानम्
इति आशयः। इतः परं परार्थानुमानं नाम किम् इति विषयमधिकृत्य पश्यामः। अनुमानं विभजते स्वार्थमिति। स्वार्थानुमानं नाम न्याय अप्रयोज्य अनुमानत्वम्। यस्मिन् अनुमाने न्यायः उपयुज्यते, वक्ष्यमाणलक्षणः न्यायः यस्मिन् अनुमाने उपयुज्यते तदनुमानं परार्थानुमानं नाम न्यायप्रयोज्यमनुमानं परार्थानुमानं, न्याय अप्रयोज्यमनुमानं स्वार्थानुमानम् इति आशयः। श्रूयते वा भवताम्? मन्दं मन्दं श्रूयते। पूर्णं तथैव जातं वा? निमेषात् पूर्वं तथा आसीत्, ततः पूर्वं सम्यक् श्रुतमासीत्। इदानीमपि किञ्चित् न्यूनता दृश्यते। तर्हि गत्वा पुनरागच्छामि। मन्दं मन्दं श्रूयते। सर्वेभ्यः इयं प्रार्थना, किञ्चित् प्रतीक्षां कुर्मः। श्रूयते वा इदानीं? नवीन महाभागः श्रूयते वा? श्रूयते श्रूयते श्रूयते। एकवारं पङ्क्तिः पठ्यते। स्वार्थानुमानं नाम न्याय अप्रयोज्यमनुमानं स्वार्थानुमानं। यत्र न्यायः नैव उपयुज्यते, वक्ष्यमाणलक्षणः न्यायः न उपयुज्यते, स्वयमेव महानसादौ भूयो दर्शनं, पुनः पर्वतसमीपं गत्वा पक्षधर्मता ज्ञानप्राप्तिः, पुनः व्याप्तिस्मरणं, पुनः परामर्शः, पुनः अनुमितिः यत्र भवति तत् स्वार्थानुमानं। न्यायस्य उपयोगं विना यत्र अनुमितिः प्राप्यते तथाविध अनुमानं स्वार्थानुमानम् इति आशयः। यत्र तावत् न्यायः प्रयुज्यते, न्यायस्य उपयोगं स्वीकृत्य परामर्शद्वारा यत्र अनुमितिः सम्पाद्यते सः परामर्शः कीदृशम् अनुमानं? परार्थानुमानम् इति उच्यते। तस्य उदाहरणम् इदानीं तत्र तर्कसङ्ग्रहे पठामः। यत्तु स्वयं धूमाद् अग्निम् अनुमाय परं प्रति बोधयितुं पञ्चावयववाक्यं प्रयुज्यते तत् परार्थानुमानम् इति। नाम स्वयं धूमात् अग्निं ज्ञातवान्, इदानीं परं प्रति अग्निः पर्वते अस्ति इति बोधनीयः। तद् बोधयितुं यत् पञ्च अवयववाक्यानि उपयुज्यन्ते,
तत् परार्थानुमानं नाम पञ्चावयववाक्यजनितः यः परामर्शः सः परार्थानुमानम् इति उच्यते। किं तत् पञ्चावयववाक्यानि इति चेत् प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति पञ्च अवयववाक्यानि भवन्ति। तत्र पर्वतः वह्निमान् इति प्रतिज्ञा, धूमवत्वात् इति हेतुः, यो यो धूमवान् सः सः वह्निमान् यथा महानसम् इति उदाहरणम्, तथा च अयम् इति उपनयः, तस्मात् तथा इति निगमनम्। पश्यन्तु, आदौ पर्वतः वह्निमान् इति कथयति वक्ता, तच्छ्रोत्रा श्रूयते तद्वाक्यं, श्रुत्वा कुतः वह्निमान् इति भवद्भिरुच्यते चेत् धूमात् इति द्वितीयम् उत्तरम्। अस्तु, धूमात् पर्वतः वह्निमान् इति कथं चेत् यो यो धूमवान् सः सः वह्निमान् यथा महानसम् इति उदाहरणम्। अस्तु, तावता पर्वतः वह्निमान् इति कथं, तथा च अयं नाम वह्निव्याप्य धूमवान् पर्वतः भवति चेत् नियमेन धूमवत्वात् पर्वतः वह्निमानेव भवति इति अत्र उच्यते, निगमनं क्रियते। तथा च एवं रीत्या पञ्चभिः वाक्यैः प्रतिपादितं यद् लिङ्गं यद् अनुमानं, किं वह्निव्याप्य धूमवान् पर्वतः इति परामर्शः, तस्मात् परामर्शात् परः श्रोतापि अग्निं प्रतिपद्यते, अग्निं जानाति इति तर्कसंग्रह वाक्यार्थः। तदेव उक्तं परार्थानुमानं नाम न्यायप्रयोज्यमनुमानं, पञ्च अवयववाक्यसमुदायः न्यायः, तस्य उपयोगं स्वीकृत्य यद् अनुमानं सम्पादितं तत् परार्थानुमानं, न्यायप्रयोज्यमनुमानं परार्थानुमानम् इति। किं ते पञ्चावयवाः के? अत्र स्वयं धूमाद् अग्निम् अनुमाय परं प्रति बोधयितुं पञ्चावयववाक्यं प्रयुज्यते, तद् परार्थानुमानम् इति उक्तम्। तत् किं पञ्चावयववाक्यानि कानि? प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति प्रतिज्ञा, हेतु, उदाहरण, उपनय, निगमनानि पञ्चावयवाः। तत्र प्रतिज्ञावाक्यं किं? पर्वतो वह्निमान् इति प्रतिज्ञा। हेतुवाक्यं किं? धूमवत्वात् इति हेतुवाक्यम्। उदाहरणवाक्यं किं? यो यो धूमवान् सः सः अग्निमान् इति उदाहरणम्। तथा च अयम् इति उपनयः, तस्मात् तथा इति निगमनम्। एकैकत्र शाब्दबोधः वर्णनीयः। प्रतिज्ञावाक्यात् कीदृशः शाब्दबोधः चेत् वह्निमदभिन्नपर्वतः इति शाब्दबोधः। धूमवत्वात् इति वाक्यात् जायमानः शाब्दबोधः धूमज्ञानज्ञाप्यत्वम् इति शाब्दबोधः जायते। यो यो धूमवान् सः सः वह्निमान् इत्यत्र द्विविधः शाब्दबोधः उच्यते। महानसं धूमवत्, महानसं वह्निमत्। महानस अन्यत् धूमवत्, महानस अन्यत् वह्निमत् इति वाक्यार्थसदुष्टयविषयकः समूहालम्बनबोधः अस्मात् उदाहरणवाक्यात् जायते इति एकपक्षः। अथवा द्वितीयपक्षः अस्ति धूमवान् धूमव्यापकवह्निमान्
अथवा धूमवान् धूमव्यापकवह्निमदभिन्नः इति उदाहरणवाक्यात् शब्दबोधः जायते। तथा च अयम्, तथा च नाम वह्निव्याप्य धूमवान् इति अर्थः। तथा च इत्यस्य अयं वह्निव्याप्य धूमवदभिन्नः अयं पर्वतः। तस्मात् तथा, तस्मात् नाम कः अर्थः? धूमज्ञानज्ञाप्य वह्निमत्वात् तस्मात् नाम तस्मात् नाम धूमवत्वात् इत्येव अर्थः। तत्र पञ्चम्यर्थः ज्ञानज्ञाप्यत्वं। ज्ञानज्ञाप्यत्वं वह्नौ अन्वेति। तथा च धूमज्ञानज्ञाप्य वह्निमदभिन्नः पर्वतः इति निगमनवाक्यार्थशब्दबोधः। इति एवं रीत्या पञ्चभिः वाक्यैः कश्चन समूहालम्बनबोधः जन्यते। तस्मात् बोधात् विशेषणतावच्छेकप्रकारकं ज्ञानं जन्यते। ततः विशिष्टवैशिष्ट्य अवगाहि परामर्शः जन्यते। ततः पर्वतो वह्निमान् इत्याकारक अनुमितिर्भवति। तर्हि पञ्चमवाक्यजनितः यः परामर्शः लिङ्गपरामर्शः, तस्मात् जायते या अनुमितिः सा किं परार्थानुमितिः। तथाविध अनुमिति करणं यद् अनुमानं तदेव परार्थम् अनुमानम् इति उच्यते। या कापि अनुमितिर्भवतु, स्वार्थानुमितिर्वा भवतु, परार्थानुमितिर्वा भवतु, स्वार्थानुमिति परार्थानुमित्योः लिङ्गपरामर्श एव करणम्। तथा च अनुमितिकरणम् अनुमानम्। अनुमितिः द्विविधा। कुतः? अनुमानस्य द्वैविध्यात् अनुमितिरपि द्विविधा। द्विविध अनुमित्योः करणं यदस्ति तद् लिङ्गपरामर्शः, स एव लिङ्गपरामर्शः करणम्। तस्मात् लिङ्गपरामर्शः अनुमानम् इति उच्यते। अत्र लिङ्गम् इति उच्यते। तस्य कः अर्थः? लिङ्गं नाम अनुमापकं, व्याप्यम् इति अर्थः। तच्च व्याप्यं क्वचित् अन्वयव्यतिरेकी अपि अस्ति, केवलान्वयी अपि अस्ति, केवलव्यतिरेकी अपि अस्ति। वह्निव्याप्यः यः अस्ति धूमः, सः अन्वयव्यतिरेकी अस्ति। अन्वयव्यतिरेकी नाम कोऽर्थः इति चेत् अन्वयेन व्यतिरेकेन च व्याप्तिमतु अन्वयव्यतिरेकी। यस्मिन् हेतौ अन्वयव्याप्तिरपि अस्ति, व्यतिरेकव्याप्तिश्च वर्तते, तत् सः हेतुः अन्वयव्यतिरेकी इति उच्यते। अन्वयव्याप्तिर्नाम पूर्वमेव अस्माभिः दृष्टं। किमिति? हेतुव्यापकसाध्यसामानाधिकरण्यम्। हेतुः धूमः, हेतुव्यापकं धूमः यत्र यत्र तत्र तत्र वह्निः। तर्हि धूमव्यापकं साध्यं वह्निः, तत्सामानाधिकरण्यं धूमे अस्ति इति कृत्वा धूमे अन्वयव्याप्तिः वर्तते। व्यतिरेकव्याप्तिर्नाम कोऽर्थः? व्यतिरेकः नाम अभावः। तथा च साध्याभावहेत्वभावयोः या व्याप्तिः सा व्यतिरेकव्याप्तिः इति उच्यते। तदपि अत्र हेतौ धूमे अस्ति इति वक्तव्यम्। कथमस्ति इति उच्यते? साध्याभावव्यापकीभूत अभावप्रतियोगित्वम्। इयमेव व्यतिरेकव्याप्तिस्वरूपम्। पश्यन्तु, साध्याभावः वन्यभावः यत्र यत्र ह्रदादौ तत्र सर्वत्रापि धूमाभावः विद्यते। तर्हि वन्यभावव्यापकीभूतः यो अभावः धूमाभावः, तत्प्रतियोगित्वं धूमे वर्तते इति कृत्वा धूमे व्यतिरेकव्याप्तिरपि अस्ति, अन्वयव्याप्तिरपि अस्ति इति कृत्वा धूमरूपं यद् लिङ्गं तद् अन्वयव्यतिरेकी इति उच्यते। अन्वयेन इति व्यापकसामानाधिकरण्यरूपव्याप्तिमान् इत्यर्थः। व्यतिरेकेन, व्यतिरेकः नाम अभावः,
तथा च साध्याभावहेत्वभावयोः व्याप्तिः व्यतिरेकव्याप्तिः। इयं च व्याप्तिः यत्र यत्र वन्यभावः तत्र तत्र धूमाभावः इति। यत्र पदवीप्सया वन्यभावती यावती धूमाभावग्रहणे यावत्पदस्य व्यापकत्वपरतया धूमाभावे वन्यभावव्यापकत्वं लभ्यते। यत्र यत्र वन्यभावः तत्र तत्र धूमाभावः इति कथनेन यत्र यत्र इति वीप्सया कः अर्थः लभ्यते? वन्यभावती यावती धूमाभावः विद्यते इति अर्थः लभ्यते। तर्हि वन्यभावती यावती इत्यस्य यावत्पदस्य व्यापकत्वम् अर्थः। तर्हि वन्यभावव्यापकः धूमाभावः इति अर्थः लभ्यते। तर्हि वन्यभावव्यापकधूमाभावः तत्प्रतियोगित्वं व्यतिरेकव्याप्तेः स्वरूपं। तथा च वन्यभावः यत्र यत्र ह्रदादौ तत्र तत्र धूमाभावः तत्प्रतियोगित्वं धूमे वर्तते इति कृत्वा धूमः हेतुः किं जातं? व्यतिरेकी अपि जातं। तदेव वन्यभावव्यापकः धूमाभावश्चेत् धूमाभावव्याप्यः भवति वन्यभावः। वन्यभावे धूमाभावव्याप्यत्वं च लभ्यते इति उक्तम्। न्यायबोधिनी पंक्तिः पठ्यते। अन्वयेन इति व्यापक सामानाधिकरण्यरूपं व्यापक सामानाधिकरण्यरूप व्याप्तिमान् इत्यर्थः। अत्र एकवारं पुनः अन्वयव्याप्तिस्वरूपम् उक्त्वा समन्वयं किञ्चित् प्रदर्शयामि, सावधानं शृण्वन्तु। सिद्धान्तव्याप्तिस्वरूपं हेतुव्यापकसाध्यसमानाधिकरण्यम्। हेतुव्यापकत्वं नाम हेतुसमानाधिकरण अत्यन्ताभाव अप्रतियोगित्वम्। तथा च हेतुसमानाधिकरण अत्यन्ताभाव अप्रतियोगी यत् साध्यं तत्समानाधिकरणत्वम् एव अत्र अन्वयव्याप्तिस्वरूपम् इति उच्यते। हेतुः धूमः, हेत्वधिकरणं पर्वतः, तद्वृत्तिः यो अभावः न हि वन्यभावः किन्तु जलाभावः, तत्प्रतियोगी जलम्, अप्रतियोगी भवति वह्निः। तर्हि अप्रतियोगी साध्यं वह्निः, तदधिकरणं महानसं, तद्वृत्तित्वमेव धूमे वर्तते इति। धूमे धूमसमानाधिकरण अत्यन्ताभाव अप्रतियोगी साध्यसामानाधिकरण्यरूपं सिद्धान्तव्याप्तिस्वरूपं तत्रापि अन्वयव्याप्तिस्वरूपं पर्वतः वह्निमान् धूमादित्यत्र धूमे हेतो वर्तते इति कृत्वा धूमः वह्निव्याप्यः, धूमः वह्निव्याप्तिमान्, धूमः वह्निनिरूपित अन्वयव्याप्तिमान् इति उच्यते। अत्रैव वह्निनिरूपित व्यतिरेकव्याप्तिरपि अस्ति धूमे। कथं? व्यतिरेकव्याप्तिस्वरूपं किं? साध्याभावव्यापकीभूत अभावप्रतियोगित्वं व्यतिरेकव्याप्तिस्वरूपं। साध्यं वह्निः, साध्याभावः वन्यभावः। यत्र यत्र वन्यभावः जलह्रदादौ तत्र तत्र धूमाभावः इति। साध्याभावव्यापकः अभावः धूमाभावः, तत्प्रतियोगित्वं धूमे वर्तते इति। धूमे वह्नेः व्यतिरेकव्याप्तिरपि आगता इति। धूमः अन्वयव्याप्तिमान् अपि वर्तते, व्यतिरेकव्याप्तिमान् च वर्तते इति कृत्वा अन्वयेन व्यतिरेकेण च व्याप्तिमत् अन्वयव्यतिरेकी इति उच्यते। यथा वह्नौ साध्ये धूमवत्वं, तत्र दृष्टान्तः। यत्र धूमः तत्र अग्निः यथा महानसमिति अन्वयव्याप्तिरपि धूमे विद्यते। यत्र वह्निर्नास्ति तत्र धूमः अपि नास्ति इति यथा ह्रदः इति व्यतिरेकव्याप्तिरपि धूमे वर्तते इति कृत्वा धूमः अन्वयव्यतिरेकी इति अत्र उच्यते। एवञ्च न्यायबोधिनी मध्ये किञ्चित् द्रष्टव्यम्। एवञ्च वन्यभावनिष्ठ व्याप्तेः इदानीं
व्यतिरेकव्याप्तिः कयोः वर्तते इति चेत् साध्याभावहेत्वभावयोः विद्यते। साध्याभावहेत्वभावयोः विद्यते। वन्यभावं व्यापकः धूमाभावः, धूमाभावव्याप्यः वन्यभावः। तर्हि धूमाभावव्याप्तिरेव वन्यभावे वर्तते। धूमाभावव्याप्तिरेव वन्यभावे वर्तते। तथा च धूमाभावव्याप्तिः वन्यभावे वर्तते, सा व्याप्तिः कथं धूमे नीयते इति चेत् व्याप्त्याश्रयः वन्यभावः, तद्व्यापकीभूतः भावः धूमाभावः, तत्प्रतियोगित्वं धूमे इति रीत्या वन्यभावे विद्यते धूमाभावव्याप्तिः। तादृशव्याप्तिः स्वाश्रयीभूत वन्यभावव्यापकीभूत अभावप्रतियोगित्वसम्बन्धेन धूमे नीयते अस्माभिः। सा एव व्यतिरेकव्याप्तिमान् धूमः इति अस्माभिः उच्यते। धूमव्यापकवन्यधामानादिगण्यरूप अन्वयव्याप्तिमान् च वर्तते धूमः इति कृत्वा अयं च धूमः अन्वयव्यतिरेकी इति गीयते। व्यतिरेकी परामर्श, अन्वयव्याप्ति परामर्श, अवगाहि परामर्शः कः? धूमव्यापकवन्यसमानाधिकरण धूमवान् पर्वतः इति अन्वयव्याप्ति अवगाहि परामर्शः। व्यतिरेकव्याप्ति अवगाहि परामर्शस्तु ईदृशः वन्यभावव्यापकीभूताभावप्रतियोगी धूमवान् पर्वतः इति व्यतिरेकव्याप्ति अवगाहि परामर्शः इति तत्र तत्र आकारभेदः अपि द्रष्टव्यः। इतः परं केवलान्वयी एतत् श्वः अनुवर्तते। अत्र अद्य स्थापयामः। भोः एकनिमेषः। धन्यवादः। संयोजकवर्यान् सम्प्रार्थ्यन्ते एतेभ्यः धन्यवादसमर्पणाय। नमस्सभायै एकादश दिवसीय राष्ट्रीय कार्यशालायां दिनचतुष्टयं यावत् अस्मान् स्वीय वाग्व्यापारेण अनुग्रहं कृतवद्भ्यः श्री डॉक्टर आर् नवीन महाभागेभ्यः हार्दिकान् धन्यवादान् व्याहरामि। इतः परमपि एतादृश कार्यक्रमे अस्मान् अनुग्रहम् इतोपि अपेक्षते। तदपि सम्प्रार्थ्य पुनरेकवारं महान् धन्यवादः समर्पयामि। सम्प्रार्थ्य विरम्यते मया। एकनिमेषः नवीन महाभागः। अहम् अन्येषां म्यूट् निवारयामि। तेषां प्रश्नावकाशाय कल्प्यते अधुना। येन प्रश्नः प्रष्टुम् इष्यते तेन अन्म्यूट् कृत्वा भाषणं कर्तुं शक्यते। भागगृहीतॄणां कृते एका सूचना। अन्म्यूट् कृत्वा सन्देहः अस्ति चेत् पृच्छन्तु कृपया। महोदय स्वार्थ अनुमाने कथं न्यायः न अस्ति? तत्रैव अपि अस्ति खलु? तत्र भवति चेत् तद् अनुमानं परार्थानुमानं। यत्र स्वयमेव महानसादौ धूमात् अग्निः अथवा धूमाग्नियोः न श्रूयते। नवीन महाभागः ध्वनिः न श्रूयते। श्रूयते? इदानीं श्रूयते। श्रूयते वा? श्रूयते। यत्र स्वयमेव महानसादौ धूमाग्नियोः
व्याप्तिं गृहीत्वा स्वयमेव तत्र धूमेन वन्यन्वितिं सम्पादयति तत्र स्वार्थानुमानम् इति उच्यते। परस्य उपकारः किमपि नास्ति, तत्र परेण किमपि वाक्यप्रयोगोऽपि न क्रियते। तादृशस्थले तत् स्वार्थानुमानम् इति उच्यते। यत्र तावत् परेण अस्माकं कृते बोधनं क्रियते तत्र तथाविध वाक्यम् उपयुज्य वाक्यार्थज्ञानं सम्पाद्य अस्माभिः अनुमितिः क्रियते चेत् तथाविध अनुमितिः परार्थानुमितिः इति उच्यते इति अयमेव भेदः। तत्र स्वार्थानुमाने वाक्यस्य प्रयोगः अथवा उपकारः किमपि नास्ति खलु, स्वयमेव खलु अनुमितिः सम्पाद्यते। अस्तु महोदय। महोदय महानसादौ इत्युक्ते किं महोदय? महानसं नाम किचन्। धन्यवादः महोदय। इतोपि प्रश्नाः सन्ति वा? श्रीमतां सविधे प्रश्नाः सन्ति चेत् पृच्छन्तु। सन्देहनिवृत्तिं कुर्वन्तु इति प्रार्थना। अस्तु, पुनरेकवारं धन्यवादं वितीर्य विरमामः। श्वः मध्याह्ने 12:30 सिद्धाः भवामः।